ओम श्री गुरुभ्यो नमः। हरि ओम। ओम नेत्राजन्यः ओम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः अष्टाय नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः श्रीकृष्णाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षिताय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः। उत्तिष्ठन्नवदुषाचाः यदेवं बालकः यतेषां विरोधेन ब्रह्मकर्मसमारभेत् ॐ भोः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यं ॐ सत्सद्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात् मापो ज्योतिरसमृतं ब्रह्माभूर्भस्वरम्। श्री भगवदाग्नेय भगवत्रीतिर्पञ्चमे शोभने तृतीय मुहूर्ते श्री महाविष्णुराग्नेय प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वैवस्वतमन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिकचान्द्रमानेन श्री प्लवनामसंवत्सरे शुभपक्षे शुभतिथौ शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषविशिष्टायाम् अस्यां शुभतिथौ अस्य शतमानस्य गोत्रस्य नाम्नस्य गौतमसुपुत्रस्य गोपालाचार्यनामस्य सत्यवतीनामस्य यामिनीनामस्य धामिनीनामस्य सहकुटुम्बानां गौतमसुपुत्रस्य मनिरामाचार्यनामस्य लक्ष्मीनरसिंहनामस्य सहकुटुम्बानां गौतमसुपुत्रस्य कृष्णमाचार्यनामस्य सूर्यमणिनामस्य ऐश्वर्यनामस्य हेमन्तनामस्य सहकुटुम्बानां ब्रह्मर्षिपुत्रस्य अमरदीपनामस्य कल्याणीनामस्य अक्षतलक्ष्मीनामस्य ऋतिकानामस्य सहकुटुम्बानां सनातनपुत्रस्य अशोकचार्यनामस्य लक्ष्मीबाईनामस्य सन्तोषकुमारनामस्य नवज्योतिनामस्य कार्तिकेयनामस्य भानुप्रियनामस्य स्वातिनामस्य सहकुटुम्बानां उपनयनपुत्रस्य अशोक यादवनामस्य रूपालीनामस्य कौशिकनामस्य तुरल यादवनामस्य सहकुटुम्बानां सुवर्णपुत्रस्य चन्द्रमूर्तिनामस्य वैशालीनामस्य सहकुटुम्बानां पालपुरपुत्रस्य वेङ्कटरमणारेड्डीनामस्य श्रीदेवीनामस्य साईमनस्विनामस्य साईमनोहरनामस्य सहकुटुम्बानां शिरसालपुत्रस्य नारायणनामस्य अन्नपूर्णनामस्य शशाङ्कनामस्य कृष्ण साईनामस्य सहकुटुम्बानां पालपुरपुत्रस्य कृष्णारेड्डीनामस्य उमानामस्य साईप्रीतमरेड्डीनामस्य सहकुटुम्बानां इरिकनोलपुत्रस्य शरच्चन्द्रारेड्डीनामस्य सुप्रियानामस्य भगवान् रेड्डीनामस्य शोभानामस्य सहकुटुम्बानां कोर्दनोलपुत्रस्य हर्षवर्धनरेड्डीनामस्य मनीषानामस्य नरसिंहरेड्डीनामस्य इंदुमतीनामस्य सहकुटुम्बानां सांख्यानन्दपुत्रस्य श्रीधरनामस्य विजयलक्ष्मीनामस्य श्रीकान्तनामस्य अनुजनामस्य वर्णिकानामस्य श्रीनाथनामस्य श्रवन्तीनामस्य सहस्रनामस्य सहकुटुम्बानां कश्यपपुत्रस्य मुकेश जयसिंहनामस्य सोनेनामस्य विकासनामस्य अभिषेकनामस्य सहकुटुम्बानां शर्मनोलपुत्रस्य महिपालरेड्डीनामस्य मंजुलानामस्य यशवन्तरेड्डीनामस्य कवितानामस्य सहकुटुम्बानां सौरसेनपुत्रस्य मनोचार्यनामस्य सुजातानामस्य
कृष्णानन्दस्य बालाजीवेङ्कटनाथस्य सह कुटुम्बानां धावटभद्रस्य वेङ्कटरमणानन्दस्य वेङ्कटरमणानन्दस्य लक्ष्मीनाथस्य सह कुटुम्बानां अपवनसुभद्रस्य वंशीकृष्णनाथस्य निमदानन्दस्य सह कुटुम्बानां वैद्रुतमहारसुभद्रस्य विजयकुमारनाथस्य कल्याणीनाथस्य विष्णुवर्णिकानाथस्य जीवनसूर्यानाथस्य सह कुटुम्बानां विपरीचन्द्रपुत्रस्य विकासनाथस्य पावनीनाथस्य लक्ष्मीश्रीनाथस्य वैभवनाथस्य सह कुटुम्बानां विपरीचन्द्रपुत्रस्य विकासनाथस्य पावनीनाथस्य लक्ष्मीश्रीनाथस्य वैभवनाथस्य सह कुटुम्बानां अक्षतलपुत्रस्य बालशङ्करनायुडुनाथस्य अनितनायुडुनाथस्य सह कुटुम्बानां युगुलपालपुत्रस्य मल्लेशनाथस्य नागमणिनाथस्य परमेश्वरनाथस्य साहित्यानाथस्य माधवनाथस्य सह कुटुम्बानां उपलपुत्रस्य नागवेङ्कटसन्दीपनाथस्य मौनिकानाथस्य ज्ञानचेतनरामनाथस्य वेङ्कटरामनाथस्य श्यामलानाथस्य सह कुटुम्बानां क्षणकलपुत्रस्य नटकेष्टानन्दस्य नागराणीनाथस्य मनीश्वरनाथस्य सात्विकनाथस्य मन्विकनाथस्य मनम्मानाथस्य सह कुटुम्बानां पैडिपालपुत्रस्य बाबुरावनाथस्य शिवकुमारनाथस्य कृष्णकिरणनाथस्य विनय कार्तिकनाथस्य कीर्तिमाधुरीनाथस्य कियानाथस्य रोहितानाथस्य सह कुटुम्बानां पशुपतिनलपुत्रस्य सत्यनारायणनाथस्य चन्द्रकलानाथस्य नवीनकुमारनाथस्य सुनीतानाथस्य सहर्षनाथस्य लक्ष्मीनाथस्य सह कुटुम्बानां यारकुलपुत्रस्य मोहन रेड्डिनाथस्य वाणीनाथस्य ऋषिकेश रेड्डिनाथस्य सह कुटुम्बानां चरकुनालपुत्रस्य वेणुगोपाल रेड्डिनाथस्य उमादेवीनाथस्य हर्षवर्धन रेड्डिनाथस्य हरिवर्धन रेड्डिनाथस्य सह कुटुम्बानां पशुपतिनलपुत्रस्य शिवप्रसादनाथस्य स्वातिनाथस्य सरस्वतीनां सुब्बारावनाथस्य वेङ्कटरमणानन्दस्य सह कुटुम्बानां भारद्वाजपुत्रस्य फणिरामनाथस्य शेषुनाथस्य वेङ्कटश्रीकान्तनाथस्य सह कुटुम्बानां कौण्डिन्यपुत्रस्य नरेन्द्रगौडनाथस्य विनयकुमारगौडनाथस्य अवन्तिकानाथस्य सह कुटुम्बानां कौण्डिन्यपुत्रस्य श्रीधरगौडनाथस्य राधिकानाथस्य सौम्यानाथस्य विजयशालिगौडनाथस्य श्राव्यानाथस्य सह कुटुम्बानां कौण्डिन्यपुत्रस्य नागभूषणगौडनाथस्य स्वरूपिणीनाथस्य साईलीलागौडनाथस्य संकेतानाथस्य सह कुटुम्बानां जगदाभरणपुत्रस्य वेङ्कटरमणमूर्तिनाथस्य अरुणनाथस्य फल्गुनीनाथस्य सह कुटुम्बानां रामानुजपुत्रस्य सन्दीपनाथस्य श्रावणीनाथस्य श्रेयांसनाथस्य सह कुटुम्बानां बाष्पन्दब्रह्मर्षिपुत्रस्य नागराजनाथस्य श्रीलतानाथस्य शिवकुमारनाथस्य आकाङ्क्षानाथस्य सह कुटुम्बानां रविकुलपुत्रस्य चन्द्रमौळीनाथस्य बकुलादेवीनाथस्य पृथ्वीनाथस्य सुष्मानाथस्य निर्भयनाथस्य सह कुटुम्बानां नागस्यपुत्रस्य शान्तिस्वरूपपात्रानाथस्य प्रबलीनाथस्य अय्यानाथस्य सह कुटुम्बानां मिथुनकुलपुत्रस्य ईश्वररावनाथस्य सत्यवतीनाथस्य लोकेशनाथस्य नन्दितानाथस्य गुरुचरणनाथस्य मिहिरानाथस्य किशोरनाथस्य श्रीलतानाथस्य निखिलानाथस्य निखितानाथस्य गान्धीनाथस्य निधिकुमारीनाथस्य निधेश्रीनाथस्य सह कुटुम्बानां आत्रेयसुभद्रस्य सूर्यनारायणमित्रनाथस्य कर्णश्रीनाथस्य सह कुटुम्बानां कौण्डिन्यपुत्रस्य कनकराजुनाथस्य सीतानाथस्य रत्विकनाथस्य रक्षितानाथस्य सह कुटुम्बानां दक्षिणमहामणिपुत्रस्य शङ्करनाथस्य लक्ष्मीदेवीनाथस्य
मनोहरनन्यस्य भानुतेजनन्यस्य मिहिरानन्यस्य गौतमनन्यस्य सहकुटुम्बानां जिलकरगोत्रस्य पवनकुमारनन्यस्य पद्मावती गणमनन्यस्य साम्यनन्यस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य अक्षतरावनन्यस्य सुवर्णनन्यस्य संहितानन्यस्य चरितानन्यस्य सहकुटुम्बानां वार्धुलस्य गोत्रस्य साम्बशिवदीपट्टनन्यस्य शरदानन्यस्य श्राव्यानन्यस्य श्रुतिनन्यस्य प्रभादेवीनन्यस्य सहकुटुम्बानां वरिष्ठमहर्षिगोत्रस्य साई दिनेशनन्यस्य श्रावणिनन्यस्य श्रीहन्नन्यस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहनरावनन्यस्य एरुगनन्यस्य साई प्रेक्षनन्यस्य प्रीतिनन्यस्य सहकुटुम्बानां चंद्रगोत्रस्य संतोष कुमारनन्यस्य रजितानन्यस्य वेंकटम्मानन्यस्य सहकुटुम्बानां गौतमगोत्रस्य पट्टाभि रामाचार्यनन्यस्य माधवेनन्यस्य सहकुटुम्बानां भार्गवगोत्रस्य रविचन्द्रनन्यस्य रामानन्दीनन्यस्य सहकुटुम्बानां आत्रेयगोत्रस्य एम वंशनन्यस्य लक्ष्मीविजयनन्यस्य लक्ष्मीप्रज्ञानन्यस्य सहकुटुम्बानां एलूरुगोत्रस्य रवीन्द्रनाथरेड्डन्यस्य सुभाषरेड्डन्यस्य निहारिकारेड्डन्यस्य कार्तिकारेड्डन्यस्य रामसुब्बारेड्डन्यस्य नागलक्ष्मीनन्यस्य सहकुटुम्बानां काश्यपरिषगोत्रस्य अनुजनन्यस्य विजयनन्यस्य सहकुटुम्बानां काश्यपरिषगोत्रस्य प्रवीणकुमारनन्यस्य उमानन्यस्य ऋत्विक्नन्यस्य मानसीनन्यस्य सहकुटुम्बानां मुख्यमंत्री सरोजिनी बायनान्यस्य भाग्यानन्यस्य श्रीनिवासनान्यस्य कवितानन्यस्य सिद्धार्थनन्यस्य सहस्रनं सहकुटुम्बानां सोमनाथगोत्रस्य इंदिराबायनन्यस्य मोहन शिवकुमारनन्यस्य श्रुतिनन्यस्य अभिषेकनं सहकुटुम्बानां पुरीगोत्रस्य राजेन्द्रनन्यस्य निर्मलानन्यस्य नितेशनन्यस्य प्रणेशनं सहकुटुम्बानां कुरसलगोत्रस्य अभिषेकनन्यस्य रेणुकानन्यस्य आदित्यनन्यस्य रेणांशनन्यस्य सहकुटुम्बानां भारद्वाजगोत्रस्य चतुर्षानन्यस्य उमानन्यस्य विनायकनं सहकुटुम्बानां पशुपतिगोत्रस्य अशोककुमारनन्यस्य शारदानन्यस्य हरीशनन्यस्य विक्टोरियानन्यस्य दियानन्यस्य स्निग्धानन्यस्य सहकुटुम्बानां पाण्डवगोत्रस्य बालकृष्णानन्यस्य मंजुलानन्यस्य नीरजानन्यस्य तेजस्विनन्यस्य तेजस्विनन्यस्य देवांशनन्यस्य सहकुटुम्बानां बलवृषगोत्रस्य सत्यवतीदेवनन्यस्य फणिकुमारनन्यस्य श्रीगौरीनन्यस्य निष्कानन्यस्य अर्जुननन्यस्य पार्थसारथिनन्यस्य रमेश वेदानन्यस्य श्रीरामनं सहकुटुम्बानां तुगर्णगोत्रस्य ध्यानन्द्यतनन्यस्य वरलक्ष्मीनन्यस्य वाणेशनन्दनन्यस्य नागराजु यादवनन्यस्य सहकुटुम्बानां पुरमानगोत्रस्य रोशनन्यस्य इन्दुनन्यस्य अक्षितानन्यस्य निष्ठानन्यस्य सहकुटुम्बानां कन्नगुडगोत्रस्य साई किरणनन्यस्य प्रतिभानन्यस्य षण्मुखनन्दनन्यस्य सहकुटुम्बानां भारद्वाजगोत्रस्य रतन बालराजनन्यस्य संध्या राणीनन्यस्य ऐश्वर्यानन्यस्य शिलानन्यस्य कार्तिकेयराजनं सहकुटुम्बानां जमदग्निगोत्रस्य शंकररामनन्यस्य शोभाराणीनन्यस्य शिवकुमारनन्यस्य राधिकानन्यस्य गायत्रीनन्यस्य महेशनन्यस्य श्रियानन्यस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य जयरामगौडनन्यस्य राणीनन्यस्य अरुणकुमारनन्यस्य निकितानन्यस्य हर्षवर्धनन्यस्य सहकुटुम्बानां चंद्रपालगोत्रस्य हरिप्रसादरेड्डन्यस्य ज्योतिरानन्यस्य जितेन्द्रप्रसादरेड्डी मुनीन्द्रप्रसादरेड्डी सहकुटुम्बानां
षडजरामोदरस्य जयकुमारनाम्नस्य तथा देवीनाम्नस्य आरुद्रनाम्नस्य आर्यनाम्नस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासुगोडनाम्नस्य काव्यानाम्नस्य प्रावीनाम्नस्य यशस्विनां सहकुटुम्बानां आरुड्डगोत्रस्य हनुमन्तरावणाम्नस्य लक्ष्मीनाम्नस्य पार्थानाम्नस्य स्वातिनाम्नस्य रुक्मिणीनाम्नस्य आदित्यनां सहकुटुम्बानां पुनपुनगोत्रस्य कोटेश्वर रावणाम्नस्य शेषकुमारेणाम्नस्य वेङ्कटसायिनाम्नस्य हर्षितानाम्नस्य सहकुटुम्बानां पालकैगोत्रस्य सोमय्यनाम्नस्य रूपादेवीनाम्नस्य शरण्यनाम्नस्य लितीशानाम्नस्य दिनेशनाम्नस्य सहकुटुम्बानां शिवगोत्रस्य साईकिरणाम्नस्य हेमलतानाम्नस्य शैलजानाम्नस्य पद्मनाम्नस्य सहकुटुम्बानां मुदुरुपालगोत्रस्य सुधाकररेड्डिनाम्नस्य सरोजनाम्नस्य वंशीकृष्णनाम्नस्य हरिदिव्यानाम्नस्य स्वरादेवीनाम्नस्य मयूखानाम्नस्य सहकुटुम्बानां तङ्गुटूरुगोत्रस्य वरुणकुमाररेड्डी कृष्णतन्मिहानाम्नस्य मदनमोहनरेड्डिनाम्नस्य भूलक्ष्मीदेवीनां सहकुटुम्बानां कौण्डिन्यगोत्रस्य कौण्डिन्यगोत्रस्य धनचक्रगौण्डान्यस्य राजेश्वरीनाम्नस्य हर्षवर्धनगौण्डान्यस्य सहकुटुम्बानां सनातनगोत्रस्य सिद्धार्थनाम्नस्य प्रियदर्शनाम्नस्य शोभाराणां सहकुटुम्बानां मोदनगोत्रस्य राम गोपालरेड्डिनाम्नस्य श्रावणीनाम्नस्य गोवर्धनरेड्डिनाम्नस्य विजयलक्ष्मीनाम्नस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य वेणुगोपालनाम्नस्य वाणीश्रीनाम्नस्य विनीतनाम्नस्य प्रत्युषनाम्नस्य सहकुटुम्बानां कोमनोलगोत्रस्य अच्युतरेड्डिनाम्नस्य पद्मनाम्नस्य राजेशरेड्डिनाम्नस्य अमर्तानां सहकुटुम्बानां पेदपालगोत्रस्य रविशङ्करनाम्नस्य रजनीनाम्नस्य उमामहेश्वरनाम्नस्य विजयलक्ष्मीनां सहकुटुम्बानां वसिष्ठगोत्रस्य विश्वनाथ रवीन्द्रनाम्नस्य निर्मलानाम्नस्य अभिजित्नां सहकुटुम्बानां भारद्वाजगोत्रस्य मदनारायणनाम्नस्य निखिलानां सहकुटुम्बानां काश्यपगोत्रस्य रमादेवीनाम्नस्य मनोजनाम्नस्य सूर्यरावणां सहकुटुम्बानां कौण्डिन्यगोत्रस्य हरिहर भास्कर पल्लवशर्मानाम्नस्य मीनाक्षी देवीनाम्नस्य तेजस्विनां सहकुटुम्बानां टङ्गुटोलगोत्रस्य संतोषरेड्डिनाम्नस्य वशश्रीनाम्नस्य हंसनेरेड्डिनाम्नस्य प्रजयरेड्डिनां सहकुटुम्बानां कौण्डिन्यगोत्रस्य वसन्तगौडनाम्नस्य साहित्यज्योतिनाम्नस्य दीपांशगौडां दक्षिणां सावित्रीणां सहकुटुम्बानां मृगोलगोत्रस्य वीरप्रवीणरेड्डिनाम्नस्य चैतन्यनाम्नस्य आदर्शाम्नस्य निर्वाणां सहकुटुम्बानां मुनगोलगोत्रस्य वीरप्रवीणरेड्डिनाम्नस्य चैतन्यनाम् आदर्शनिर्वाणां सहकुटुम्बानां शिवगोत्रस्य संजयकुमारनाम्नस्य स्टेल्लानाम्नस्य सूर्यकुमारनाम्नस्य कार्तिकेयनां सहकुटुम्बानां नागेन्द्रमहर्षिगोत्रस्य ललितकुमारनाम्नस्य मनीषानाम्नस्य रेणुकानाम्नस्य धीर्नाम्नस्य ध्रुवनाम्नस्य गौतमकुमारनाम्नस्य सहकुटुम्बानां गौरवगोत्रस्य मणिनाम्नस्य सौजन्यनाम्नस्य वेङ्कटनागरितेशनं सहकुटुम्बानां सूर्यकुलगोत्रस्य राजेन्द्रनाम्नस्य सुरेखानाम्नस्य शिवरामकृष्णप्रसादनाम्नस्य बालाजीप्रसादनाम्नस्य कलावतीनाम्नस्य सहकुटुम्बानां
कमलावतीनाम्यस्य सह कुटुम्बानां धनञ्जयगोत्रस्य वीरवेङ्कटसत्यनारायणवर्मनाम्यस्य वाणीनाम्यस्य सृजनवर्मनाम्यस्य लक्ष्मीश्रुतिनाम्यस्य अयन्नाम्यस्य ऋषीनाम्यस्य सह कुटुम्बानां वधिष्ठभद्रस्य वेङ्कट सोमराजनाम्यस्य शिल्पानाम्यस्य धियानाम्यस्य अर्जुननाम्यस्य सह कुटुम्बानां श्रीवत्सलभद्रस्य जगन्मोहनरावनाम्यस्य भावनानाम्यस्य साईमानसनाम्यस्य भारतीनाम्यस्य सह कुटुम्बानां राजनानभद्रस्य श्रीकल्याणनाम्यस्य सुधा राणीनाम्यस्य श्रीवैष्णवीनाम्यस्य सह कुटुम्बानां रेणुलभद्रस्य अश्विन रेड्डिनाम्यस्य पावनीनाम्यस्य टीना रेड्डिनाम्यस्य रेयान रेड्डिनाम्यस्य दुर्गाप्रसादनाम्यस्य सुब्बलक्ष्मीनाम्यस्य सह कुटुम्बानां यशवंत वेंकट साईकुमारनाम्यस्य श्यामिका गौरीप्रियानाम्यस्य सह कुटुम्बानां सुवर्णसहोदरस्य अग्निमित्रनाम्यस्य श्रुतिनाम्यस्य आरुष्णाम्यस्य ज्ञानेश्वरनाम्यस्य रत्नमालानाम्यस्य सह कुटुम्बानां परेकिगोत्रस्य अरुणकुमारनाम्यस्य पपीतानाम्यस्य गुणाद्यानाम्यस्य गुणवर्धनाम्यस्य सह कुटुम्बानां परेकिगोत्रस्य अनिलकुमारनाम्यस्य सद्यस्वप्नानाम्यस्य सुदीक्षानाम्यस्य सुवंशिकानाम्यस्य चंद्रकलानाम्यस्य सह कुटुम्बानां चरुकुलगोत्रस्य मोहन रेड्डिनाम्यस्य सजितानाम्यस्य श्रीलवनीन्द्रनाम्यस्य श्रीलक्ष्मणानाम्यस्य राजारेड्डिनाम्यस्य सह कुटुम्बानां कमण्डलगोत्रस्य रविगौडनाम्यस्य मंगम्मानाम्यस्य साईराम गौडनाम्यस्य तुलसीनाम्यस्य सह कुटुम्बानां चिन्निशेट्लगोत्रस्य वेंकटपुरुषरंकार्तिकनाम्यस्य मधुरिमानाम्यस्य महालक्ष्मी सायधृतिनाम्यस्य श्रीनिवासरावनाम्यस्य सत्यवतीनाम्यस्य सह कुटुम्बानां काप्रवेणगोत्रस्य राजय्यनाम्यस्य अंजम्मानाम्यस्य कृष्णानाम्यस्य गंगामणिनाम्यस्य श्रीकान्तनाम्यस्य मुरळीनाम्यस्य ज्योत्सानंद कुटुम्बानां पचिकामगोत्रस्य राधाकृष्णनाम्यस्य ममतानाम्यस्य दीपकनाम्यस्य वैशल्यनाम्यस्य वेंकटरावनाम्यस्य लीलानाम्यस्य सह कुटुम्बानां पशुपलेटगोत्रस्य श्रीकान्तनाम्यस्य ममतानाम्यस्य श्रेयान्नाम्यस्य मुकुन्दाम्यस्य अनुराधानां सह कुटुम्बानां कौंडिन्यसहोदरस्य श्रीनिवासराजनाम्यस्य कृष्णकुमारनाम्यस्य ऋषिकेशनाम्यस्य श्रीलक्ष्मीनाम्यस्य सह कुटुम्बानां रेचर्लगोत्रस्य चन्द्रशेखररेड्डिनाम्यस्य माधुरीनाम्यस्य साईकृष्णरेड्डिनाम्यस्य वज्रम्मानाम्यस्य सह कुटुम्बानां पार्वतीकलगोत्रस्य पुल्लयनाम्यस्य हेमनाथनाम्यस्य सिद्धार्थ साईचन्द्रनाम्यस्य भार्गवी चारुहासनाम्यस्य सह कुटुम्बानां भार्गवीनाम्यस्य चारुहासनाम्यस्य सूर्यतेजनाम्यस्य सह कुटुम्बानां कौंडिन्यसहोदरस्य श्रीधरगौडनाम्यस्य रजितानाम्यस्य हर्षवर्धनाम्यस्य परिणयनां सह कुटुम्बानां जलचट्टगोत्रस्य प्रभाकररेड्डिनाम्यस्य वाणीश्रीनाम्यस्य नागर ईश्वररेड्डिनाम्यस्य सह कुटुम्बानां कौंडिन्यगोत्रस्य प्रदीपनाम्यस्य पद्मावतीनाम्यस्य वसन्तीनाम्यस्य बालमहेश्वरनां सह कुटुम्बानां क्षणकुलगोत्रस्य नागराणीनाम्यस्य मणीश्वरनाम्यस्य सात्विकनाम्यस्य मन्विकनाम्यस्य मनम्मानं सह कुटुम्बानां पुलिगोल्लगोत्रस्य दुर्लभवेङ्कटेश्वरनाम्यस्य वेङ्कटरत्ननाम्यस्य रमेशं सह कुटुम्बानां सनातनगोत्रस्य श्रीनिवासनाम्यस्य पूर्णमानाम्यस्य राहुलनाम्यस्य रम्यश्रीनां सह कुटुम्बानां बलिशट्लगोत्रस्य
वेंकटेश्वरलुनान्यस्य लक्ष्मीनान्यस्य वेंकटसाई चैतन्यानंद सहकुटुम्बानां मोरप्रभद्रस्य विजयकुमारान्यस्य नागलक्ष्मीनान्यस्य संतोषकुमारान्यस्य अनुरानान्यस्य जाह्नवीनान्यस्य श्रेयानान्यस्य साईकिरणान्यस्य राजेश्वराणां सहकुटुम्बानां कौंडिन्यवद्रस्य प्रदीप्नान्यस्य पद्मावतीनान्यस्य वसन्तीनान्यस्य बालमहेश्वरान् सहकुटुम्बानां क्षणप्रभद्रस्य नागराणीनान्यस्य मणीश्वरान्यस्य सात्विकनान्यस्य मन्यज्ञान्यस्य मनम्मानं सहकुटुम्बानां कौंडिन्यमुनिवद्रस्य नरसिंहानान्यस्य सुमित्रानान्यस्य लक्ष्मीवतीनान्यस्य गीतानान्यस्य वेदानान्यस्य आराध्यनान्यस्य सहकुटुम्बानां कौंडिन्यमुनि गुडिगोलभद्रस्य दొడ్డ వెంకటేశ్వరునాన్యस्य वेंकटरत्न रमेशन् सहकुटुम्बानां सनातनभद्रस्य श्रीनिवासनान्यस्य पूर्णिमानान्यस्य राहुलनान्यस्य रम्यश्रीनां सहकुटुम्बानां मणिशेट्लगोत्रस्य वेंकटेश्वरलुनान्यस्य लक्ष्मीनान्यस्य कुंटकुलभद्रस्य नागराजुनान्यस्य कृष्णवीरेनान्यस्य विनीतानान्यस्य अक्षतानान्यस्य भ्रमराम्बानां सहकुटुम्बानां गिरिराजलभद्रस्य श्रीनिवासरावनान्यस्य धनलक्ष्मीनान्यस्य आदित्यनान्यस्य पार्थसारथिनान्यस्य सहकुटुम्बानां कौंडिन्यवद्रस्य सुनीलनान्यस्य श्रीकलानान्यस्य धीरजनान्यस्य सञ्जनानं सहकुटुम्बानां प्रज्ञानेश्वरस्य विजयगोपालान्यस्य लक्ष्मीकुमारनान्यस्य शरदचन्द्रानान्यस्य लास्यनान्यस्य सिद्धान्त जयचन्द्रानां सहकुटुम्बानां सतीशसूर्यभद्रस्य नागभूषणान्यस्य ललितानान्यस्य वीरेन्द्रनान्यस्य सुमनश्रीनान्यस्य आश्रितनान्यस्य अनीशनान्यस्य आद्यानान्यस्य अयान्शन् सहकुटुम्बानां वेदभद्रस्य कुमारबाबुनान्यस्य प्रशान्तनान्यस्य यजुर्वेदकुमारनान्यस्य वेंकटरमणानान्यस्य आनन्दमन् सहकुटुम्बानां संगमभद्रस्य मधुसूदनरावनान्यस्य पद्मावतीनान्यस्य हरिप्रसादनान्यस्य मधुसूदनरावनान्यस्य पद्मावतीनान्यस्य हरिप्रसादनान्यस्य मंजुलानान्यस्य गगनश्रीनान्यस्य चंद्रप्रकाशनान्यस्य ज्योत्स्नाप्रियानान्यस्य देवसेनां सहकुटुम्बानां पैडिपार्वतस्य मनेन्द्ररेड्डिनान्यस्य लिंगारेड्डिनान्यस्य वसुमतीनान्यस्य विजयभास्कररेड्डिनान्यस्य हरिप्रियानान्यस्य तन्वीरेड्डिनान्यस्य मन्वीरेड्डिनान्यस्य सहकुटुम्बानां यनिचन्द्रभद्रस्य किरणकुमारनान्यस्य माधवीनान्यस्य चिन्मयादित्यनान्यस्य लिङ्गन्नान्यस्य सुभद्राणां सहकुटुम्बानां वाग्दालभद्रस्य लिङ्गन्नान्यस्य लावण्यनान्यस्य सञ्जनान्यस्य मणिहासनां सहकुटुम्बानां चण्डेश्वरभद्रस्य विवेकानन्दनान्यस्य लीलावतीनान्यस्य विक्रान्तनान्यस्य पद्मिनीनान्यस्य मनस्विनान्यस्य हर्षिनां सहकुटुम्बानां तलाटिभद्रस्य शेखरनान्यस्य सरलितानान्यस्य दीक्षानां सहकुटुम्बानां कपिलमहर्षिभद्रस्य राजेश्वरनान्यस्य पुष्पानांस्य अभिषेकनां श्रुतिप्रियानां सहकुटुम्बानां मात्रेयभद्रस्य वेंकटगोपालकृष्णमूर्तिनान्यस्य सत्यपालसुन्दरनान्यस्य वेंकटसूर्यच्युतराम सुब्बारावनान्यस्य लीला हरिप्रियानान्यस्य सहकुटुम्बानां मार्कण्डेयभद्रस्य श्रीनिवासनेतानान्यस्य मारुतिनेतानान्यस्य लक्ष्मीकानान्यस्य नितीशानान्यस्य ऋतिकानां सहकुटुम्बानां गार्गेयभद्रस्य सन्ध्याराणीनान्यस्य रवीनान्यस्य भास्करनान्यस्य सहकुटुम्बानां भार्गवरेश्वरस्य वंशीकृष्णनान्यस्य ललितानां सहकुटुम्बानां शौरार्यभद्रस्य विश्वनाथनान्यस्य प्रतापयादवनान्यस्य साधनायादवनान्यस्य श्रेयाणीयादवनान्यस्य नितीक्षानान्यस्य सहकुटुम्बानां ओम श्री
भगवताग्नेय भगवत्प्रीत्यर्थं प्रासन्ध्यां श्रीदेवी पशुपतिदेवता पूजां च करिष्यामः। ध्यानम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तुते। श्रीमात्रे नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि सिंहासनार्थम् अक्षतान् समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि के शुद्ध आचमनीयं शुद्धोदकस्थानं शुद्ध आचमनीयं समर्पयामि। श्रीमात्रे नमः। वस्त्रार्थं पुष्पाणि समर्पयामि। श्रीमात्रे नमः। ओम श्रीमात्रे नमः। वस्त्रार्थं पुष्पाणि यज्ञोपवीतार्थम् अलङ्करणार्थम् अक्षतानि समर्पयामि। श्रीमात्रे नमः। नानाविध परिमलपत्रपुष्पपूजां च निर्माणं करिष्ये। ओम प्रकृते नमः। विकृते नमः। विद्याय नमः। श्रद्धाय नमः। विभूते नमः। सुरभ्ये नमः। परमात्मिकाय नमः। वाचे नमः। पद्मालयाय नमः। पद्माय नमः। सुजये नमः। स्वाहाय नमः। स्वधाय नमः। सुधाय नमः। धन्याय नमः। हिरण्मयाय नमः। लक्ष्मी नमः। नित्यपुष्टाय नमः। विवाहवर्ते नमः। आदित्ये नमः। दित्ये नमः। दीप्त्याय नमः। वसुधाय नमः। वसुधारिण्ये नमः। कमलाय नमः। कान्ताय नमः। कामाक्षे नमः। क्रोधसम्भवाय नमः। अनुग्रहप्रदाय नमः। बुद्धये नमः। अनघाय नमः। अलोकाय नमः। हरिवल्लभाय नमः। अमृताय नमः। दीप्त्याय नमः। दुष्टये नमः। दैर्घ्यनाशिन्ये नमः। प्रीतिपुष्करिण्ये नमः। शान्ताय नमः। शुद्धमाल्याम्बराय नमः। प्रियाय नमः। भास्कर्ये नमः। बिल्वनिलयाय नमः। वरारोहाय नमः। तस्मिन्ये नमः। वसुन्धराय नमः। उदाराङ्गाय नमः। हरण्ये नमः। हेममारण्ये नमः। धनदान्यगत्ये नमः। सिद्धये नमः। त्रिणसौम्ये नमः। शुभवेश्मगदानन्दाय नमः। वरलक्ष्मे नमः। वसुप्रदाय नमः। हिरण्यप्राकाराय नमः। समुद्रधन्याय नमः। जयाय नमः। मंगलादेव्यै नमः। विष्णुवाक्यस्थलस्थिताय नमः। नारायणसमाश्रिताय नमः। दारिद्र्यवंशिन्ये नमः। सर्वोपद्रवमारिण्ये नमः। दुर्गाय नमः। महाकाल्ये नमः। ब्रह्मा विष्णुदेवात्मिकाय नमः। त्रिकालज्ञानसम्पन्नाय नमः। भुवनेश्वर्ये नमः। ओम श्रीमात्रे नमः। नानाविध परिमलपत्रपुष्पपूजां समर्पयामि। धूपम् साक्षात् दीपं दर्शयामो नैवेद्यमो भोर्भुवस्सुवः। नैवेद्यमो भोर्भुवस्सुवः। देवस्य धीमहि धियो यो नः प्रचोदयात् तच्चन्वर्तेन परिशिञ्चामि अमृतमस्तमृतमश्चनमसि ऊर्जस्करकं बलकं स्वमाद्यं पानीं मस्तप्रक्षाल्य पादप्रक्षाल्यं कृत्वा आत्मनेन अर्पयामि। श्रीमात्रे नमः। ओम श्रीमात्रे नमः। ताम्बूलार्थं मक्षितनमर्पयामि। मङ्गलनीराजनम्
नीराजनस्य नीराजनं शुद्ध आत्मनि समर्पयामि मंत्रपुष्पं दादाय प्रसादाय नमो वयं वै श्रवणाय कुर्महे समें गामाय गामेश्वरो वै श्रवणोदत् वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वं तत्पुरो नमः तस्थिरति भूतेषु गुहाय तस्थिरति भूतेषु गुहायां विश्वमूर्तिषु व्यक्तः सम्मचक्कारः समिन्द्रस्वगं रुद्रस्वगं विष्टत्वं ब्रह्मत्वं प्रजापति वृन्दाभावो ज्योतिरसमृतं ब्रह्मपूर्वस्वरं नारायणाय विद्महे वसुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात् विज्ञानस्वविद्यानां विश्वसर्वभूतानां ब्रह्मादिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे असुदा शिवं वेदोक्तमतं दिव्या मातृपुष्पनमस्कार नमस्कार शास्त्रांग नमस्कार अवलं नमस्कार पूजन समर्पयामि मंत्रहीनं क्रियाहीनं भक्तेन परमेश्वरे पूजनं यादेवति भूतं दस्तमनियाद्यावाहनादि षोडशोपचार पूजां समर्पयामि।